संप्रचोदके तवान् सर्वेषु वेदेषु ब्रह्मण्यस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्ति कर्मणि योगस्थ कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यो समे भूत्वा समत्वं योग उच्यते दूरेण व्यहरणं कर्म बुद्धियोगं धनञ्जय बुद्धौ शरणमन्यश्च कृपणां फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योग्याय युज्यस्व योगकर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्तः फलं गच्छत्यनायमाम् यदा ते मोहकलिलं बुद्धिर्पतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधवचला बुद्धि तदा योगमवाप्स्यसि